శివానందలహరిలోని 31వ శ్లోకం నుండి 50 వరకు. నాలం వా పరమోపకారకమిదం త్వేకం పశూనాం పతే పశ్యన్ కుక్షిగతాన్ చరాచరగణాన్ బాహ్యస్థితాన్ రక్షితుం సర్వామత్యపలాయనౌషధమతిజ్వాలాకరం భీకరం నిక్షిప్తం గరళం గళేన గిళితం నోద్గీర్ణమేవ త్వయా ज्वालोग्रस्सकलामरातिभयेदः क्ष्वेळयः कथं वा त्वया दृष्टः किञ्च करे धृतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धगुटिका वा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशां स्वामिन्न स्थिरदेवतानुसरणा यासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवद् धैर्यं चेदृशमात्मनस्थितिरियं चान्यः कथं लभ्यते भृश्यन् देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमदुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो दृष्ट्वा दृष्ट्वमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे सांभतवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन् निजशरीरागार शुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायाम्भुधिमाधरेण सुमनः सङ्गासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तर रमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवा सोमसद्गुणसेवितो मृगधरः पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालसुखाविष्कृतः ज्ञानानन्त्यमहौषधिः सुफलता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वत्रे दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेष्वभीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकण्डने जिह्वा चित्तशिरोङ्घ्रिहस्तनयना श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुर्मामेव च
गाम्भीर्यं परिखापदं घनधृतिः प्राकारवुद्यद्गुणा स्तोमश्चाप्तबलं घनेन्द्रियचयो द्वाराणि देहस्थितः विद्यावस्तुसमृद्धिरित्यखिलसामग्रिसमेते सदा दुर्गातिप्रियदेवमामकमनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्यादिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मासर्यमोहादय स्थान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविकण्डनोस्त जन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति कुतोभिः छन्दश्शाकिशिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधाधारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यजवृथा सञ्चारमन्यैरलं नित्यं शङ्करपादपद्मयुगळी नीडे विहारं कुरु आकीर्णेन कराजिकान्तिविभवैरुद्यः सुधावैभवैः राधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छा विहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुद्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिता पुण्यप्रवाळाश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाश्च सद्वासनाः ज्ञानानन्दसुधामरन्दलहरि संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलशहृत्सद्वासनाविष्कृतं शम्भुध्यानसरोवरं व्रजमनोहं सावतं सस्थिरं किं क्षुद्राशयफल्वलभ्रमणसञ्जाताश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपादाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटली माक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्मसंवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम् भृङ्गीचानटनोत्कटः करिमदग्राही स्फुरन्माधवा ह्लादो नादयुतो महासितवपुः पञ्चेषुणा चादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। नमः पार्वतीपतये हर हर महादेव।